सर्वेभ्यो नमो नमः। देववाणी संस्कृतम ई गुरुकुलम यूट्यूब चलदृश्यम प्रति भवतां सर्वेषां हार्दिकं स्वागतम्। मित्राणि, संस्कृत संभाषणार्थम इति कक्षायाम् अद्य वयम् एकस्य प्रत्ययस्य अर्थं विचारयिष्यामः। सः प्रत्ययः वर्तते तुमुन्। आज हम इस कक्षा में एक प्रत्यय के अर्थ को विचार करते हैं, फिर उसके वाक्य भी बनाएंगे। ये संस्कृत संभाषण के लिए वीडियो बनाई जा रही हैं। ये तुमुन् प्रत्यय है। तुमुन् प्रत्यय का तुम शेष रहता है, समीचीनम। और इस तुम को भी कहीं पर इतुम हो जाता है, कहीं पर तुम रहता है। अभी हम बता देंगे आपको। इसका अर्थ होता है के लिए। ये धातु के पीछे लगता है, तो जिस धातु के पीछे लगाएंगे उस धातु का अर्थ होगा के लिए। भुज से लगाया तो खाने के लिए, पीने के लिए, जाने के लिए, आने के लिए, देखने के लिए अर्थ हो जाता है। इंग्लिश में टू लगाते हैं, जैसे टू ईट, टू रीड, टू वॉच, अथवा फर लगाते हैं, जैसे फॉर ईटिंग, फॉर वॉचिंग। तो के लिए अर्थ में यह संस्कृत में तुमुन् प्रत्यय का प्रयोग होता है। अब मैं आपको कुछ धातुओं से इसको लगा करके यहां दिखला देता हूं। पठ से लगा करके पठितुम बन जाता है। ये इतुम लग गया इसमें। गम से गंतुम, यहां पर तुम लगा है, इतुम नहीं लगा है। अर्च से अर्चितुम, माने अर्चना के लिए, पूजा के लिए। गंतुम जाने के लिए। पठितुम माने पढ़ने के लिए। भुज भोक्तुम खाने के लिए। गाई गातुम गाने के लिए। ग्रह ग्रहीतुम पकड़ने के लिए। चोरी चोरयितुम चुराने के लिए। जीव जीवितुम जीने के लिए। जा जातुम जानने के लिए। त्रि तो तरितुम तरने के लिए, तैरने के लिए, तैरने के लिए। दा दातुम देने के लिए। धाव धावितुम दौड़ने के लिए। आगच्छन्तु इदानीं वाक्य निर्माणं कुर्मः। अहं पठितुम् इच्छामि। अहं पठितुम् इच्छामि। भवान् पठितुम् इच्छति। भवती पठितुम् इच्छति। सः पठितुम् इच्छति। रामः पठितुम् इच्छति। वयं पठितुम् इच्छामः। भवन्तः पठितुम् इच्छन्ति। भवत्याः पठितुम् इच्छन्ति। ते पठितुम् इच्छन्ति। गन्तुम्। अहं गन्तुम् न इच्छामि। भवान् गन्तुम् इच्छति। भवती गन्तुम् इच्छति। सः गन्तुम् न इच्छति। वयं गन्तुम् न इच्छामः। भवन्तः गन्तुम् इच्छन्ति। भवत्यः गन्तुम् इच्छन्ति। ते गन्तुम् इच्छन्ति। अर्च अर्चितुम्। अहम् ईश्वरम् अर्चितुम् इच्छामि। अहम् ईश्वरम् अर्चितुम् इच्छामि। भवान् अपि ईश्वरम् अर्चितुम् इच्छति। भवती अपि ईश्वरम् अर्चितुम् इच्छति। सः निराकारम् ईश्वरम् अर्चितुम् इच्छति। अहम् अपि निराकारम् ईश्वरम् अर्चितुम् इच्छामि। भवान् अपि निराकारम्
एव ईश्वरम् अर्चितुम् इच्छति। भवती अपि निराकारम् ईश्वरम् अर्चितुम् इच्छति। वयं निराकारम् ईश्वरम् अर्चितुम् इच्छामः। भवन्तः अपि निराकारम् ईश्वरम् अर्चितुम् इच्छन्ति। भवत्यः अपि निराकारमेव ईश्वरम् अर्चितुम् इच्छन्ति। ते अपि निराकारमेव ईश्वरम् अर्चितुम् इच्छन्ति। भुज भोक्तुम् अहं भोक्तुं न गच्छामि। भवान् भोक्तुं गच्छति। भवती भोक्तुं न गच्छति। सः सर्वदा भोक्तुम् इच्छति। वयं भोक्तुम् इदानीं गच्छामः। भवन्तः इदानीं भोक्तुं मा गच्छन्तु। भवत्यः अपि इदानीं भोक्तुं मा गच्छन्तु। ते भोक्तुं गच्छन्तु। गै गातुम् अहं गातुं न जानामि। अहं गातुं न जानामि। भवान् समीचीनं गातुं जानाति। भवती अपि अतीव सुंदरं गातुं जानाति। सः अपि गातुं जानाति। वयं गातुं न जानीमः। वयं गातुं न जानीमः। भवन्तः गातुं जानन्ति। भवत्यः गातुं जानन्ति। ते अपि गातुं जानन्ति। ग्रह ग्रहीतुम् अहं चोरं ग्रहीतुं गच्छामि। भवान् चोरं ग्रहीतुं गच्छतु। भवती चोरं ग्रहीतुं मा गच्छतु। सः चोरं ग्रहीतुं गच्छेत्। वयं चोरं ग्रहीतुं गच्छामः। भवन्तः अपि चोरं ग्रहीतुं गच्छन्तु। भवत्यः चोरं ग्रहीतुं मा गच्छन्तु। ते चोरं ग्रहीतुं अवश्यमेव गच्छन्तु। चोरी चोरयितुम् अहं चोरयितुं न इच्छामि। भवान् अपि चोरयितुं न इच्छति। भवती अपि कस्यचित् वस्तु न चोरयितुम् इच्छति। सः कदाचित् चोरयितुम् इच्छति। वयं कदाचिदपि न चोरयितुम् इच्छामः। न कस्यचिदपि मनुष्यस्य वस्तूनि न चोरयितुम् इच्छामः। भवन्तः अपि कस्यचित् वस्तूनि न चोरयितुम् इच्छन्ति। भवत्यः अपि न चोरयितुम् इच्छन्ति। ते कदाचित् चोरयितुम् इच्छन्ति। अस्तु, जीवितुम् अहं जीवितुम् इच्छामि। भवान् अपि जीवितुम् इच्छति। भवती अपि जीवितुम् इच्छति। सः अपि जीवितुम् इच्छति। वयं 100 वर्षाणि जीवितुम् इच्छामः। भवन्तः अपि 100 अधिकानि वर्षाणि जीवितुम् इच्छति। भवन्तः अपि 100 उपरि जीवितुम् इच्छन्ति। भवत्यः अपि 100 उपरि जीवितुम् इच्छन्ति। ते अपि जीवितुम् इच्छन्ति। ज्ञातुम्
अहम वेदान ज्ञातुम इच्छामि। भवान अपि वेदादीन ग्रंथान ज्ञातुम इच्छति। भवती अपि उपनिषदः ज्ञातुम इच्छति। सः वेदादि ग्रंथान् न ज्ञातुम इच्छति। वयं वेदादीन ग्रंथान् ज्ञातुम इच्छामः। भवन्तः अपि वेदादीन ग्रंथान् ज्ञातुम इच्छन्ति। भवत्यः अपि वेदादीन ग्रंथान् ज्ञातुम इच्छन्ति। ते वेदादीन ग्रंथान् ज्ञातुम न इच्छन्ति। तरितुम अहम तरितुम न जानामि। भवान तरितुम जानाति। भवती अपि किंचित किंचित तरितुम जानाति। सः समीचीनतया तरितुम जानाति। वयं तरितुम जानीमः। भवन्तः समीचीनतया तरितुम जानन्ति। भवत्यः अपि समीचीनतया तरितुम जानन्ति। ते अपि समीचीनतया तरितुम जानन्ति। दातुम अहम धनम दातुम इच्छामि। भवान धनम दातुम न इच्छति। भवती धनम दातुम न इच्छति। सः अपि धनम दातुम न इच्छति। वयं सर्वदा धनानि दातुम इच्छामः। भवन्तः कदाचित् धनं दातुम इच्छन्ति। भवत्यः तु सर्वदा धनं दातुम इच्छन्ति। ते कदाचित् केभ्यश्चित् मनुष्येभ्यः धनं दातुम इच्छन्ति। धावितुम अहं धावितुम गच्छामि। अहं प्रातः काले धावितुम गच्छामि। भवान् अपि प्रातः धावितुम गच्छति। भवती अपि प्रातः प्रतिदिनं धावितुम गच्छति। सः अपि प्रतिदिनं धावितुम उद्याने गच्छति। वयं प्रतिदिनं धावितुम प्रातः गच्छामः। भवन्तः अपि प्रतिदिनं प्रातः धावितुम गच्छन्ति। भवत्यः अपि सर्वदा प्रातः धावितुम गच्छन्ति। ते अपि धावितुम प्रातः अवश्यमेव गच्छन्ति। तो महोदय, ये हमने संस्कृत के वाक्य बनाए। सबका अर्थ है के लिए। के लिए मैंने पहले ही बता दिया था, एक बार फिर बतला देता हूं। पठतुम पढ़ने के लिए, गंतुम जाने के लिए, अर्चतुम पूजा करने के लिए, भोक्तुम खाने के लिए, गातुम गाने के लिए, ग्रहीतुम ग्रहण करने के लिए, पकड़ने के लिए, चोरयतुम चुराने के लिए, जीवितुम जीने के लिए, ज्ञातुम जानने के लिए, तरितुम तैरने के लिए, दातुम देने के लिए, आवितुम दौड़ने के लिए। तो इस प्रकार से आप और भी धातुओं से ये तुमुन प्रत्यय लगा करके अभ्यास कीजिएगा। इसी प्रकार से मैं इस प्रत्यय के और भी धातुओं को आपके लिए वीडियो के माध्यम से लाऊंगा और अन्य प्रत्ययों को भी लाऊंगा। इन प्रत्ययों का प्रयोग हमारे संभाषण में परम आवश्यक होता है। अस्तु अत्रैव विरमामः। सर्वेभ्यो नमो नमः। शीघ्रं पुनर्मिलामः।